उत्कटसुन्दरदन्तिमुखं भुजगेन्द्रसुसर्पगदावरणं गजनीलगजेन्द्रगणाधिपते प्रणतोऽस्मि विनायकहस्तिमुखम् सुरसुरगणपतिसुन्दरकेशं ऋषिगणपति यज्ञसमानं भव गणपति पद्मशरीरं जय जय गणपति दिव्यनमस्ते गजमुखवक्त्रं गिरिजापुत्रं गणगुणमित्रं गणपतिबिसप्रियं करधृतपरशुन्नं गणपानं कबलितपद्मरुचिं सुरपतिवन्यं सुन्दररुत्तं सुरचितमणिमकुटम् प्रणमत देवं प्रकटिकतालं षड्गिरितालमिदं तत्तच्छड्गिरितालमिदं लम्बोदरवरकुञ्जासुरकृत कुङ्कुमवर्णधरं श्वेतसशृङ्गं मोदकहस्तं प्रीतिसवनसफलम् नयनत्रयवरडागविभूषित नानागणपतितं तत्तत्नानागणपतितं धवलितजलधर धवलितचन्द्रं फणिमणिकिरणविभूषितखड्गं तनुविषहरशूलकपालं हर हर शिव शिव गणपतिमभयं कटतट विगलित बद जल जलधित गणपतिवाद्यमिदं कटतट विगलित बद जल जलधित गणपतिवाद्यमिदं तत्तत् गणपतिवाद्यमिदं तदिन्नं तदिकुतदियन कुकुतत्ति कुकुतकिट दिङ्दिङ्गु दिगुन कुकुतत्ति तत्तजं जं तदित तज्जं जं तदित तकट जं जं तदित तजं जं तदित तदित न तदनुनिमित तनुनिमित तकटकिटं तकिटं तां तकटकिट तत्तं शशिकलित मौलिनं शूलिनं तकटकिट तत्तं विमलशुभकमलजलपादुकं पानिनं दित्तकिट तत्तं नमत गणगुणकथित शोभनं शोभितं दित्तकिट तत्तं ऋतुबलसरसिज विशानकं पोषणं तकटकिट तत्तं फलसफलकदलिफलं मोदनं मोदकं दित्तकिट तत्तं प्रणत गुरु शिवतनय गणपति తాళనం అందరికీ నమస్కారం. నా పేరు ధ్రువాదేవు. నేను ఇప్పుడిప్పుడే సంగీతం నేర్చుకున్నాను. మీకు ఈ వీడియో నచ్చితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు ధ్రువ రాగం.